श्री गुरुभ्यो नमः हरिः ओम श्री परमगुरुभ्यो नमः हरिः ओम श्रीमदानंद तीर्थ भगवत्पादाचार्येभ्यो नमः हरिः ओम। अथ श्री राघवेन्द्राष्टाक्षर स्तोत्रम्। गुरुराजाष्टाक्षरं स्यात् महापातकनाशनं एकैकमक्षरं चात्र सर्वकाम्यार्थसिद्धिदं रकारोच्चारणमात्रेण रोगः निर्नसंशयः घकारेण बलं पुष्टिः आयुस्तेजश्च वर्धते वकार अनात्र लभते वांछितार्थान्न संशयः द्रकाराणाघराशिस्तु द्राव्यते द्रुतमेव हि यकारेण यमाद्भादो वार्यते नात्र संशयः नकारेण नरेन्द्राणां पदमाप्नोति मानवः मकारेणैव माघेन्द्रम् ऐश्वर्यं याति मानवः गुरोर्नाम्नाश्च माहात्म्यम् अपूर्वं परमाद्भुतं तन्नामस्मरणादेव सर्वाभीष्टं प्रसिद्ध्यति तस्मान्नित्यं पठेद्भक्त्या गुरुपादरतः सदा श्रीराघवेन्द्राय नमः इत्यष्टाक्षरमन्त्रतः सर्वान् कामान् अवाप्नोति नात्र कार्याविचारणा अष्टोत्तरशतावृत्तिं स्तोत्रस्यास्य करोति यः तस्य सर्वार्थसिद्धिः स्यात् गुरुराजः प्रसादतः। एतदष्टाक्षरास्यात्र माहात्म्यं वेत्ति कः पुमान् पठनादेव सर्वार्थ सिद्धिर्भवति नान्यथा स्वामिना राघवेन्द्राख्य गुरुपादाब्जसेविना कृतमष्टाक्षरस्तोत्रं गुरुप्रीतिकरं शुभम्। इति श्रीगुरुजगन्नाथदासार्यविरचितं श्रीराघवेन्द्राष्टाक्षरस्तोत्रं सम्पूर्णं श्रीकृष्णार्पणमस्तु।